ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम् घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जै ददतीं गणान्तविलसाक्षितां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महान् पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ नमः चण्डिकायै ॐ क्लीं ऋषिरोवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपते विलोक्यं यज्ञभागश्च ऋतमदबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवां कौबेरमथयाम्यं च चक्राते वर्णस्य च तावेव पवनब्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः ऋताधिकाराः त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभां तां देवीं संसरन्त्य पराजितां तयास्माकं वरो दत्तो यथा पत्सु स्मिताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरां जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुभुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतास्मरणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतामृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मी सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्वै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतस्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनित्यविधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनित्यविधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनित्यविधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता
नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। इन्द्रियाणि मधिष्ठात्रे भूतानां चाखिलेषु या भूतेषु श्रुतं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगात् नमस्तस्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगात् नमस्तस्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगात् नमस्तस्यै नमो नमः।
सुतासुरैः पूर्वमभीष्टसंशया तथा सुरेन्द्रेण दिनेषु सेविता करोतु शानः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्यददैतपातितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मिता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरोवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययो तो ये जानभ्या नृपनन्दन साम्रवीतान् सुरान् शुभ्रूर्भवद्भिस्तूयते त्रका शरीरकोशस्तस्याः समुद्भूता विविच्छिवा स्तोत्रं ममेतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे सुषुमेन पराजितैः शरीरकोशाद्यात्तस्याः पार्वत्या निश्चिताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्वृतायां तो कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताशया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डमुण्डश्च मृत्युः शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्त्रे स्त्रीमहाराज भासयन्ति हिमाचलं नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काव्यशो देवी गृहतां च सुरेश्वरा श्रीरत्नमति चार्वाङ्गी द्योतयन्ति दिशस्विषा साधु तिष्ठन्ति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गदस्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्तिते गृहे ऐरावतः समानीतो गदरत्नं पुरन्दरात् पारिजातस्तरुश्चायं तथैवच्चैः सवाहयः विमानं हंससंयुक्ते मत्तिष्ठति तेङ्गणे रत्नभूतमिहानीतं यदा सीदेद्वासोद्भुतान् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ततो चाब्धिर्मालामम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्कान्तिता नाम शक्तिरीशतया हृता पाशसलिलराजस्य भ्रातुस्तव सरिगहे निशुम्भस्याब्जिताताश्च समस्ता रत्नजातयः वह्निरापैततो तुभ्यमग्निशौचे च भाससे एवं दैत्येन्द्ररत्नानि समस्तान्यरितानि ते श्रीरत्नमेष कल्याणी त्वया कस्मान्न गृह्यते ऋषिरोवाच निशम्येति वचः शुम्भ सतता तन्मुण्डयोः प्रेषयामास सुग्रीवं ततो दैव्यमहासुराम् इति चेति वचः सागत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं तया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां तथा स्पृह लक्ष्मणं मधुरया गिरा दूतोवाच देवी दैत्येश्वर शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु नियोजिताखिलदैत्यारिः सहिताः शृणुष्वतान् मम त्रैलोक्यमखिलं मम देवावसानुगाः यज्ञभागानहं सर्वानुपश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्नशेषतः तथैव गतरत्नं च ऋत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमस्वरत्नं ममामरैः उच्चैः सवसंज्ञप्तप्रणिपत्य समर्पितान् यानि चान्यानि देवेषु गन्धर्वेषु चर्गेषु च रत्नभूतानि भूतानि तानि मय्यैव शोभने श्रीरत्नभूतां तां देवी लोके मन्यामहे वयं सा त्वामस्मानुपागच्छ यतो रत्नभुजो वयं मां ममानुजां वापि निशुम्भमुर्विक्रमां भज त्वं तन्कृतापाङ्गे रत्नभूता शिवै यतः परमैश्वर्यमतुलां प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रजा ऋषिरोवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा येदं धार्यते जगात् देव्योवाच शक्तमुक्तं त्वया नात्र मिथ्या किञ्चित् तयोदितां त्रैलोक्याधिपते शुम्भो निशुम्भश्चापि तादृशः
किं तत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहते यो मे प्रतिफलो लोके समे भर्ता भविष्यति तदा गच्छत शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं तिरेणात्र पाणिं गृह्णातु मे लघु दूतौवाच अवलिप्तासि वै त्वं देवी ब्रूहि ममागतः त्रैलोक्येकपुमा तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवान वै युधे तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकिका इन्द्राद्याः सकला देवास्तस्तु येषां न संयुगे शुम्भादीनां कथां तेषां स्त्रीपुरुषस्य सम्मुखां सा त्वं गच्छ मयोक्ता पाशं शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि देव्योवाच एवमेतद्बलि शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञामि यत् नालोचिता पुरा स त्वं गच्छ मयोक्तं ते यदेतत्सर्वमादितः तदा चक्षा सुरेन्द्राय शतयुक्तं करोतु तत् ॐ जगदम्बार्पणमस्तु।